हरये नमः गुरुवायूरप्पा चरणं नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकं 96 विभूतियोगं त्वं हि ब्रह्मैव साक्षात् परमुरुमगिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगु नारदोऽभि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयः नागानामस्यनन्त सुरसरिदभि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु जजभयज्ञोऽसि वीरेषु पार्थः भक्तानामुत्तमस्त्वं बलमसि बलिनां धामतेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रदानं यदिह भवधृते तन्न किञ्चित् प्रभञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विगसति शनगैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्ति प्रियद्वात्मगमखिल पदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्माभिभक्ति त्रिदयमिह भवत्प्रापकं तत्र तावत् निर्भिन्नानामशेषे विषयैः भवेत् ज्ञानयोगे अधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो येधुनाद्यन्तसक्ताः नाभ्यत्यन्तं विरक्तास्त्वयि च धृतरसाः भक्तियोगो ह्यमीषां ज्ञानं त्वद्भक्तधाम वां लघुसुकृतवशान् मध्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा आविष्टं मां दुदैवात् भवजलनिति बोधायिते मध्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवादायितस्तारयेताः त्वं हृत्वा कर्णधारं गुरुमनुगुणवादायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरभिनयैः केवलं ज्ञानलुब्धाः क्लिश्यन्ते धीवसिद्धिं बहुधरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत् प्रापको वर्धतां मे ज्ञानायैवादियत्नं मुनिरभवत ते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वद्ध्याने बीगतुल्या पुनरसुकरता सिद्धसाञ्चल्यहेतोः अभ्यासादाशशक्यं तदपि वशयितुं
त्वत्कृपाचारुदाभ्यां निर्भिन्नः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च काडं जातश्रद्धोऽभिकामा नयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमनाः दोषबुद्ध्या भजस्तान् पुष्णीया भक्तिमेव द्वयि हृदयकथे मङ्क्षुणङ्क्षन्ति शङ्काः कच्चित् क्लेशार्जितार्थ क्षयविमलमधिर्नुध्यमानो जनौकैः कच्चित् क्लेशार्जितार्थ क्षयविमलमधिर्नुध्यमानो जनौकैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा चेतो मे दुःखहेतुस्तदिह गुणघनं भावय सर्वकारीति उक्त्वा शान्तो गतस्त्वां मम च गुरुविभो तादृशीं सिद्धशान्तिम् ऐलः प्राकुर्वशीं प्रत्यतिविवशमनास् सेवमाना मानश्चिरं ताम् ऐलः प्राकुर्वशीं प्रत्यतिविवशमनास् सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति कायन् त्वद्भक्तिं प्राप्य पूर्णस् सुखतरमचरत् तत्त्वदुद्धूयसङ्घं भक्तोदं संक्रिया मां पवनपुरपते हन्त मे रुन्धिरोगान् हरये नमः गुरुवायुरप्पा चरणं नारायणाखिलगुरो भगवान् नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।